अथाष्टाविंशः सर्गः। सारणस्य वचः श्रुत्वा रावणम् राक्षसाधिपम् बलमादिश्य तत्सर्वम् शुको वाक्यमथाब्रवीत्। स्थितान् पश्यसि यानेतान् मत्तानिव महाद्विपान् न्यग्रोधानिव गाङ्गेयान् सालान् हैमवतानिव। एते दुष्प्रसहाराजन् बलिनः कामरूपिणः दैत्यदानवसङ्काशा युद्धे देवपराक्रमाः। येषाम् कोटिसहस्राणि नव पञ्च च सप्त च तथा शङ्कुसहस्राणि तथा वृन्दशतानि च। एते सुग्रीवसचिवाः किष्किन्धानिलयाः सदा हरयो देवगन्धर्वैरुत्पन्नाः कामरूपिणः। यौ तौ पश्यसि तिष्ठन्तौ कुमारौ देवरूपिणौ मयीन्दश्च द्विविदश्चैव ताभ्याम् नास्ति समो युधि। ब्रह्मणा समनुज्ञातावमृतः प्राशिना बुभौ आशंसेते यथा लङ्कामेतौ मर्दितुमोजसा। यम् तु पश्यसि तिष्ठन्तम् प्रभिन्नमिव कुञ्जरम् यो बलात् क्षोभयेत् क्रुद्धः समुद्रमपि वानरः। एषोऽभिगन्ता लङ्कायाम् वैदेह्यास्तव च प्रभो एनम् पश्य पुरा दृष्टम् वानरम् पुनरागतम्। ज्येष्ठः केसरिणः पुत्रो वातात्मज इति श्रुतः हनूमानिति विख्यातो लङ्घितो येन सागरः। कामरूपो हरिश्रेष्ठो बलरूपसमन्वितः अनिवार्यगतिश्चैव यथा सततगः प्रभुः। उद्यन्तम् भास्करम् दृष्ट्वा बालः किल बुभुक्षितः त्रियोजनसहस्रम् तु अध्वानमवतीर्य हि आदित्यमाहरिष्यामि न मे क्षुत्प्रतियास्यति इति निश्चित्य मनसा पुप्लुवे बलदर्पितः। अनाधृष्यतमम् देवमपि देवर्षिराक्षसैः अनासाद्यैव पतितो भास्करोदयने गिरौ। पतितस्य कपेरस्य हनुरेकाशिलातले किञ्चिद्भिन्ना दृढहनुर्हनूमानेश तेन वै सत्यमागमयोगेन ममैष विदितो हरिः। नास्य शक्यम् बलम् रूपम् प्रभावो वानुभाषितुम् एष आशंसते लङ्कामेको मथितुमोजसा। येन जाज्वल्यते सौ वै धूमकेतुस्तवाद्य वै लङ्कायाम् निहितश्चापि कथम् विस्मरसे कपिम्। यश्चैषोऽनन्तरः शूरः श्यामः पद्मनिभेक्षणः इक्ष्वाकोणामतिरथो लोके विश्रुतपौरुषः। यस्मिन्न चलते धर्मो यो धर्मम् नातिवर्तते यो ब्राह्ममस्त्रम् वेदांश्च वेदविदाम्बरः यो भिन्द्याद्गगनम् बाणैर्मेदिनीम् वापि दारयेत् यस्य मृत्योरिव क्रोधः शक्रस्येव पराक्रमः। यस्य भार्या जनस्थानात् सीता चापि हृता त्वया स एष रामस्त्वाम् राजन् योद्धुम् समभिवर्तते। यस्यैष दक्षिणे पार्श्वे शुद्धजाम्बूनदप्रभः विशालवक्षास्ताम्राक्षो नीलकुञ्चितमूर्धजः। एषो हि लक्ष्मणो नाम भ्रातुः प्रियहिते रतः न ये युद्धे च कुशलः सर्वशस्त्रभृताम्बरः। अमर्षि दुर्जयो जेता विक्रान्तश्च जयी बली रामस्य दक्षिणो बाहुर्नित्यम् प्राणो बहिश्चरः। न ह्येष राघवस्यार्थे जीवितम् परिरक्षति एषैवाशंसते युद्धे निहन्तुम् सर्वराक्षसान्। यस्तु सव्यमसौ पक्षम् रामस्याश्रित्य तिष्ठति रक्षो गणपरिक्षिप्तो राजा ह्येष विभीषणः। श्रीमता राजराजेन लङ्कायामभिषेचितः त्वामसौ प्रतिसंरब्धो युद्धायैषोऽभिवर्तते। यम् तु पश्यसि तिष्ठन्तम् मध्ये गिरिनिवाचलम् सर्वशाखामृगेन्द्राणाम् भर्तारममितौजसम् तेजसा यशसा बुद्ध्या बलेनाभिजनेन च। यः कपीनति बभ्राज हिमवानिव पर्वतः किष्किन्धाम् यः समध्यास्ते गुहाम् सगहनद्रुमाम् दुर्गाम् पर्वतदुर्गम्याम् प्रधानैः सह यूथपैः। यस्यैषा काञ्चनीमाला शोभते शतपुष्करा
कान्तादेव मनुष्याणाम् यस्याम् लक्ष्मीः प्रतिष्ठिता एताम् मालाम् च ताराम् च कपिराज्यम् च शाश्वतम् सुग्रीवो वालिनम् हत्वा रामेण प्रतिपादितः 100 कोटिमाहुर्मणीषिणः 100 कोटिसहस्राणाम् शङ्कुरित्यभिधीयते 100 शङ्कुसहस्राणाम् महाशङ्कुरिति स्मृतः महाशङ्कुसहस्राणाम् 100 वृन्दमिहोच्यते 100 वृन्दसहस्राणाम् महावृन्दमिति स्मृतम् महावृन्दसहस्राणाम् 100 पद्ममिहोच्यते 100 पद्मसहस्राणाम् महापद्ममिति स्मृतम् महापद्मसहस्राणाम् 100 खर्वमिहोच्यते 100 खर्वसहस्राणाम् महाखर्वमिति स्मृतम् महाखर्वसहस्राणाम् समुद्रमभिधीयते 100 समुद्रसाहस्रमोघ इत्यभिधीयते 100 मोघसहस्राणाम् महौघ इति विश्रुतः एवम् कोटिसहस्रेण शङ्कूनाम् च 100 च महाशङ्कुसहस्रेण तथा वृन्दशतेन च महावृन्दसहस्रेण तथा पद्मशतेन च महापद्मसहस्रेण तथा खर्वशतेन च समुद्रेण च तेनैव महौघेन तथैव च एष कोटिमहौघेन समुद्रसदृशेन च विभीषणेन वीरेण सचिवैः परिवारितः सुग्रीवो वानरेन्द्रस्त्वाम् युद्धार्थमनुवर्तते महाबलवृतो नित्यम् महाबलपराक्रमः इमाम् महाराज समीक्ष्य वाहिनीमुपस्थिताम् प्रज्वलितग्रहोपमाम् ततः प्रयत्नः परमो विधीयताम् यथा जयस्यान्न परैः पराभवः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 28 सर्गः।